ध्वज प्रणाम 1 2 3 अंदर जरगొని ఎక్కడ లకనే ప్రార్థన స్థితిలో ఉండండి नमस्ते सदा वत्सले मातृभूमे नमस्ते सदा वत्सले मातृभूमे या हिन्दुभूमे सुखं वर्धितोऽहं त्वया हिन्दुभूमे सुखं वर्धितोऽहं महामङ्गले पुण्यभूमे त्वदर्थे महामङ्गले पुण्यभूमे त्वदर्थे पदद्वेषकायोर्नमस्ते नमस्ते पदद्वेषकायोर् नमस्ते नमस्ते प्रभो शक्तिमन् हिन्दू राष्ट्रांगभूता प्रभो शक्तिमन् हिन्दू राष्ट्रांगभूता इमे सादरं त्वां नमामो वयम् इमे सादरं त्वां नमामो वयम् त्वदीयाय कार्याय बद्धाकटीयम् त्वदीयाय कार्याय बद्धाकटीयम् शुभामासि सन्देहि तत्पूर्तये शुभामासि सन्देहि तत्पूर्तये अजय्याञ्च विश्वस्य देहि शक्तिम् अजय्याञ्च विश्वस्य देहि शक्तिम् सुशीलं जगत्यैननं ब्रह्मवे सुशीलं जगतेननं ब्रह्मवे सुतं चैव यत्कण्टकाकीर्णमार्गम् सुतं चैव यत्कण्टकाकीर्णमार्गम् स्वयं स्वीकृतं न सुगन्कारये स्वयं स्वीकृतं न सुगन्कारये समुत्कर्ष निःश्रेयसस्रैकमुग्रम् समुत्कर्षनिःश्रेयसस्यैकमुग्रम् परं सादरं नाम वीरौ व्रतम् परं सादरं नाम वीरौ व्रतम् तदन्तस्फुरत्वक्षया ध्येयनिष्ठा तदन्तः स्फुरत्वक्षया ध्येयनिष्ठा तदन्तः प्रजागर्तु तीव्रानिशम् दुरन्तः प्रजागर्तु तीव्रानिशम् जयत्री जनसम्मता कार्यशक्ति विजेत्री जनसंहता कार्यशक्ति विधायास्य धर्मस्य संरक्षणम् विधायास्य धर्मस्य संरक्षणम् परं वै भवन्येतु मे तत्स्वराष्ट्रम् परं वै भवन्येतु मे तत्स्वराष्ट्रम् समर्था भवत्वा शिशाते वृषम् समर्था भवत्वा शिशाते वृषम् भारत माता की जय भारत माता की जय ध्वज प्रणाम 1 2 3 संघ वीर